नमः ॐ विकृत्यै नमः ॐ विद्यायै नमः ॐ सर्वभूतहितप्रदायै नमः ॐ श्रद्धायै नमः ॐ विभूत्यै नमः ॐ सुरभ्यै नमः ॐ परमात्मिकाय नमः ॐ वाचे नमः ॐ पद्मालयाय नमः ॐ पद्मायै नमः ॐ सुचये नमः ॐ स्वाहाय नमः ॐ स्वधाय नमः ॐ सुधाय नमः ॐ धन्याय नमः ॐ हिरण्मयै नमः ॐ लक्ष्मी नमः ॐ नित्यपुष्टायै नमः ॐ विभावर्यै नमः ॐ आदित्यै नमः ॐ दै नमः ॐ दीप्ताय नमः ॐ वसुधाय नमः ॐ वसुधारिण्यै नमः ॐ कमलाय नमः ॐ कान्धाय नमः ॐ कामाख्यै नमः ॐ क्रोधसंभवाय नमः ॐ अनुग्रहप्रदायै नमः ॐ बुधये नमः ॐ अनघायै नमः ॐ हरिवल्लभायै नमः ॐ अशोकायै नमः ॐ अमृतायै नमः ॐ दीप्तायै नमः ॐ लोकशोकविनाशिन्यै नमः ॐ धर्मनिलयायै नमः ॐ करुणाय नमः ॐ लोकमात्रे नमः ॐ पद्मप्रियाय नमः ॐ पद्महस्ताय नमः ॐ पद्माक्षे नमः ॐ पद्मसुन्दर्यै नमः ॐ पद्मोद्भवायै नमः ॐ पद्ममुख्यै नमः ॐ पद्मनाभप्रियाय नमः ॐ रमाय नमः ॐ पद्ममाराधराय नमः ॐ देव्यै नमः ॐ पद्मिन्यै नमः ॐ पद्मगन्धिन्यै नमः ॐ पुण्यगन्धाय नमः ॐ सुप्रसन्नाय नमः ॐ प्रसादाभिमुख्यय नमः ॐ प्रभाय नमः ॐ चन्द्रवदनाय नमः ॐ चन्द्रायै नमः ॐ चन्द्रसहदर्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्ररूपायै नमः ॐ इन्द्रियाय नमः ॐ इन्दुशीतलाय नमः ॐ आह्लादजनन्यै नमः ॐ पुष्टे नमः ॐ शिवायै नमः ॐ शिकर्यै नमः ॐ सत्यै नमः ॐ विमलाय नमः ॐ विश्वजन्य नमः ॐ पुष्टये नमः ॐ दिद्र्यन्यै नमः ॐ प्रीतिपुष्करिण्यै नमः ॐ शान्ताय नमः ॐ शुक्लमाल्याम्बरायै नमः ॐ श्रियै नमः ॐ भास्कर्ये नमः ॐ बिल्बनिलयाय नमः ॐ वरारोहाय नमः ॐ यशस्विन्यै नमः ॐ वसुन्धराय नमः ॐ बुदाराङ्गाय नमः ॐ हरिण्यै नमः ॐ हेममालिन्यै नमः ॐ धनधान्ये नमः ॐ सिद्धये नमः ॐ स्त्रैसौम्याय नमः ॐ शुभप्रदायै नमः ॐ रूपवेशगतानन्दाय नमः ॐ वरलक्ष्म्यै नमः ॐ वसुप्रदायै नमः ॐ सुभायै नमः ॐ हिरण्यप्राकारायै नमः ॐ समुद्रतनयायै नमः ॐ जयाय नमः ॐ मङ्गलादेव्यै नमः ॐ विष्णुवक्षस्थलस्थितायै नमः ॐ विष्णुपत्न्यै नमः ॐ प्रसन्नाक्ष्यै नमः ॐ नारायणसमाश्रिताय नमः ॐ दारिद्र्यध्वंसिन्यै नमः ॐ देव्यै नमः ॐ सर्वोपद्रववारिण्यै नमः ॐ नवदुर्गायै नमः ॐ महाकायै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ त्रिकालज्ञानसम्पन्नाय नमः ॐ भुवनेश्वर्यै नमः ॐ श्रीमहालक्ष्मीदेव्यै नमः ॐ नित्यागतायै नमः ॐ अनन्तनित्याय नमः ॐ नन्दिन्यै नमः ॐ जनरञ्जन्य नमः ॐ नमः ॐ स्वप्रकाशस्वरूप